हरि ओम। हरि ओम। सर्वेभ्यः नमस्कारः। शुद्धिकौमुदी कक्षां प्रति सर्वेषां हार्दं स्वागतम्। तान्त्रिककारणैः किञ्चित् कक्षायाः आरम्भे विलम्बो जातः, तदर्थं क्षम्यताम्। पूर्वतनकक्षायां शुद्धिकौमुदी इति ग्रन्थस्य प्रथमे अध्याये लेखनदोषाः इति विषये वयम् अंशान् दृष्टवन्तः। अस्मिन् कालांशे रूपलिङ्गवचनादिदोषाः इति यः द्वितीयः अध्यायः अस्ति, तत्र रूपदोषाः इति विषये किञ्चित् पश्यामः। अस्मिन् द्वितीये अध्याये रूपदोषाः, लिङ्गदोषाः, वचनदोषाः इति एते विषयाः प्राधान्येन परामृष्टाः। तत्रापि विशिष्य अस्मिन् कालांशे रूपदोषाः इति विषये वयं पश्यामः। वयं बहूनां शब्दानां प्रयोगं कुर्मः। तत्र बहुत्र दोषाः भवन्ति रूपे। कानि कारणानि रूपदोषस्य इति चेत् अक्षरत्यागः, विसर्गत्यागः, अन्यवर्णनिवेशः, अल्पप्राणमहाप्राणगताः दोषाः, रूपविषये भ्रमः इति एतानि रूपदोषे कारणानि भवन्ति। एकैकशः उदाहरणानि पश्यामः। वामतः अशुद्धाः शब्दाः दत्ताः भवन्ति, दक्षिणतः शुद्धाः शब्दाः दत्ताः। तस्मिन् शुद्धतायाः किं कारणम्, अशुद्धं कथं भवति इति एकस्यां पङ्क्तौ विवरणं दत्तं भवति। बहुधा प्रादेशिकभाषाप्रभावेण वयं नन्तरम् इति शब्दम् उच्चारयामः। नन्तरम् इति अशुद्धं। नन्तरशब्दः संस्कृते नास्ति। न अनन्तरम्, अत्र कश्चित् दोषः जातः। न अन्तरम् अनन्तरम् इति भवेत्। न अन्तरयोः समासे अनन्तरम् इति रूपम्। अतः शुद्धं रूपं तु अनन्तरम् इत्येव। तथैव प्रादेशिकभाषाप्रभावेण बहुधा वयं ज्ञानम् इति वक्तव्ये ज्ञानम् अथवा ज्ञानम् इति वदामः कदाचित्, तथैव लिखामश्च। सः दोषः। ज्ञकारं केचन प्रादेशिकभाषाप्रभावतः ज्ञः इति अथवा ज्ञ इति वा उच्चारयन्ति। यथा उच्चारणं तथैव लेखनं भवति इत्यतः सः दोषः भवति। ज्ञानम् इत्येव लेखनीयम्, उच्चारणीयं च। ज्ञ इत्यत्र ज ज्ञ इत्यनयोः संयोगः भवति, अतः ज्ञानम् इति शुद्धं रूपम्। तथैव संज्ञा इति विषये अपि। संज्ञा इति शब्दः प्रसिद्धः अस्ति। सिद्धान्तकौमुद्यां वयं पठितवन्तः स्याम संज्ञाप्रकरणम् इति। संज्ञा इत्यत्रापि ज्ञकारः एव उच्चारणीयः, लेखनीयः च। प्रादेशिकभाषाप्रभावात् कदाचित् ज्ञ इति तत्र संज्ञा इति अशुद्धरूपस्य उच्चारणं लेखनं च भवितुमर्हति। अस्माभिः शुद्धं रूपं संज्ञा इत्येव लेखनीयम्, उच्चारणीयं च। अतः गकार यकार योगः एतस्मिन् शब्दे पूर्वस्मिन् शब्दे वा न इष्टः। अन्यदस्ति प्रसिद्धं पदं कठिनम् इति। प्रायः वयं सर्वेपि कठिनम् इत्येव बहुधा वदामः। कठिनम् इत्यत्र यः णकारः टवर्गपञ्चमः श्रूयते सः अस्थाने। कठिनम् इति न वक्तव्यं, न लेखनीयं च। कठिनम् इत्येव शुद्धं रूपम्। बहुत्र कदाचित् नकारः स्वाभाविकः भवति।
यथा उदाहरणार्थम् अङ्गणम् इति। अङ्गणम् इत्यत्र नकारः स्वाभाविकः, अत्र तादृशी स्थितिः नास्ति, अतः नकारः एव उच्चारणीयः। कठिनम् इति। तथैव उट्टङ्कनम् इति। उट्टङ्कणम् इति असाधुः प्रयोगः, उट्टङ्कनम् इति लेखनीयम्। कदाचित् सन्धौ नकारः निमित्तवशात् प्राप्तः भवति, किन्तु अत्र उट्टङ्कनम् इत्यत्र निमित्तवशात् नकारः न प्राप्तः, स्वाभाविकोऽपि नास्ति, अतः नत्वम् अस्थाने उट्टङ्कनम् इत्येव रूपम् अस्माभिः लेखनीयम् उच्चारणीयं च। तथैव प्रकटनम् इति शब्दः अस्ति। प्रकटनम् इत्यत्रापि नकारः नाम णत्वम् अस्थाने, तवर्गपञ्चमोपेतं रूपं प्रकटनम् एव शुद्धम्। उपसर्गनिमित्तकस्य णत्वस्य अत्र प्रसक्तिः नास्ति। बहुधा यत्र उपसर्गाः भवन्ति प्रत्यादयः, तत्र उपसर्गं निमित्तीकृत्य कदाचित् णत्वं भवति, तादृशी प्रसक्तिः अत्र नास्ति, अतः प्रकटनम् इति नकारः एव लेखनीयः, प्रकटणम् इति न। यथा पूर्वमेव उक्तं, कठिनम् इति विषये केषाञ्चित् सन्देहः अस्ति इति भाति। तत्र कठिनम् इति एतत् शुद्धं रूपम् एव। कठिनम् इति इत्यत्र नकारः न, कठिनम् इत्येव शुद्धं रूपम्। अग्रे पश्यामः। पुनः इति। यद्यपि अत्र तस्य श्रवणं हकाररूपेण भवति इत्यतः पुनः इति कदाचित् दोषेण लिखेम, तथा न लेखनीयं। पुनर् इति रेफान्तम् अव्ययं, तस्य रेफस्य विसर्गः भवति, हकारस्य न प्रसक्तिः कथमपि, अतः पुनः इति एवम् एव लेखनीयम्। तथैव मनःशब्दः सकारान्तः, अतः मनः इत्येव। मनम् इति अशुद्धं कदापि न प्रयोक्तव्यं, न वा लेखनीयं। मनम् इति रूपं प्रामादिकम्। बहुधा वयं प्रयोगं कुर्मः, दुःखम् इति शब्दः अस्ति, किन्तु लेखनकाले विसर्गं न लिखामः, एवं विसर्गः लेखनीयः। दुःखम् इत्यत्र विसर्गः श्रूयते एव, दुर् इति उपसर्गः, तस्य विसर्गः, विसर्गलोपस्तु नास्ति। दुःखम् इति एवम् अस्माभिः लेखनीयम्। प्रसिद्धः अयं शब्दः ब्रह्मा इति। वृद्ध्यर्थकस्य बृहिधातोः मनिन् प्रत्यये ब्रह्मा इति रूपम्। तत्र लेखनकाले हकारः आदौ लेखनीयः, ततः मकारः, ब्रह्मा इति रूपम्। तथैव आह्लादः इत्यत्र आह्लादः इति, आह्लादः इति वा ब्रह्मा इति वा एवं दोषयुक्तं न लेखनीयम्। आह्लादः इत्यत्र यः ह्लादी धातुः सः हकारादिः, अतः हकारः एव आदौ लेखनीयः, न तु लकारः।
अत्र केषाञ्चित् भ्रमः अस्ति इति भाति। अशुद्धं शुद्धम् इति एवं लिखितमस्ति। एतस्य अधः यद् लिखितमस्ति तानि अशुद्धरूपाणि, शुद्धरूपाणि अस्मिन् पार्श्वे लिखितानि सन्ति। तथैव अग्रे अपि अनुवर्तते। वामतः यद् लिखितमस्ति एतत् अशुद्धं रूपं, शुद्धं रूपम् अत्र दक्षिणतः भवति। तथैव अग्रिमं पदं पश्यामः, लक्ष्मीः इति। लक्ष्मीः इति विसर्गः लेखनीयः। लक्ष्मीः इति प्रथमैकवचनान्तः शब्दः। तत्र विसर्गस्य लोपः नाम सु इत्यस्य लोपः न भवति, अतः विसर्गः श्रूयते एव। तथैव श्रीः इति। श्री इति शब्दोऽपि न ञन्तः, न तु किप् प्रत्ययान्तः, अतः तस्यापि प्रथमा विभक्ति एकवचने सुलोपः नास्ति, नाम विसर्गस्य अत्र सु इत्यस्य लोपः न भवति, अतः श्रीः इत्येव शुद्धं रूपम्। अग्रिमं पदं चञ्चूः इति। चञ्चू इति दोषयुक्तं रूपं, चञ्चूः इति लेखनीयम्। अत्र विसर्गः श्रूयते, चञ्चूः इति रूपम्। अग्रिमं पदं ऋग्वेदः इति अत्यन्तं प्रसिद्धं पदं। बहुधा प्रादेशिकभाषा प्रभावतः ऋग्वेदः इति वा ऋग्वेदः इति वा एवं दोषयुक्तं लिखामः, तथा न लेखनीयं। ऋग्वेदः इति स्वरः लेखनीयः। तस्य अर्थं पश्यामः। रचयन्ते स्तूयन्ते देवाः अनया। ऋच स्तुतौ, ऋच इति धातुः, स्तुतिः इति अर्थः। तस्य क्विप् प्रत्यये ऋक् इति रूपं भवति। ऋग्वेदः, ऋग्वेदः इति। ऋक्शब्दः स्वरादिः न तु रेफादिः, अतः स्वरादिः ऋ इत्येव लेखनीयम्। तथैव ऋषिः इत्यपि। ऋषिः, ऋषिः इति शुद्धं रूपं बहुधा प्रादेशिकभाषा प्रभावतः भवति। शुद्धं रूपं तु ऋषिः इत्येव। ऋषिशब्दः गत्यर्थकात् ऋषो धातोः निष्पन्नः। ऋषति ज्ञानेन संसारपापम् इति ऋषिः। शब्दोऽयम् अपि स्वरादिः। प्रादेशिकभाषासु भ्रान्त्या कदाचित् रेफादिः लिख्यते। ऋषिः इत्येव शुद्धं रूपम्। आनन्दभट्टमहोदयस्य सन्देहः अस्ति ब्रह्मा इति शब्दस्य विषये। तस्य उच्चारणं तु ब्रह्मा इत्येव। मकारः आदौ उच्चारणीयः, हकारः अनन्तरं। लेखनं तु हकारः आदौ, मकारः तदनन्तरं। ब्रह्मा इति। अग्रिमं पदं पश्यामः, वधूः। अत्रापि सुपः लोपः न भवति, वधूः इत्येव रूपम्। प्रायः बहुधा कदाचित् विनोदः क्रियते, विसर्गः सर्वत्र योज्यते चेत् संस्कृतं भवति इति। दधि इत्यत्रापि भ्रान्त्या विसर्गः योज्यते दधिः इति, तथा नास्ति। दधि इति एतत् नपुंसकलिङ्गपदं, दधि इत्येव रूपम्। नपुंसके सुप्रत्ययस्य लोपः विहितः स्वमोर्नपुंसकात् इति सूत्रेण, अतः दधि इत्यत्र विसर्गः न श्रूयते।
श्रीप्रदा महोदय सन्देहं प्रकटयति ऋषति इत्यस्य कः अर्थः इति। ऋषि गतौ इति तत्र गत्यर्थकः ऋषि धातुः, गमनम् इत्यर्थः। कुत्र गमनम् इत्युक्ते ज्ञानेन संसारपापं गमयति, दूरीकरोति इति तात्पर्यतः अर्थः। ऋषि गतौ इति सः धातुः। अग्रिमं पदं पश्यामः। श्मश्रु इति एतत् शुद्धं रूपं। श्मश्रुः इति न। अत्रापि सुपः लोपः नाम विसर्गस्य लोपः एव, अतः श्मश्रु इति विसर्गरहितं रूपम् एव साधु। अग्रिमं पदं स्वीकुर्मः। जानु इति। अयं नपुंसकलिङ्गशब्दः इत्यतः विसर्गस्य श्रवणं नास्ति। जानु इति विसर्गरहितं रूपम् एव शुद्धं। जानुः इति नास्ति। प्रायः हिंदी भाषा प्रभावतः कदाचित् स्यालः इति रूपं स्यात् इति भ्रमः भवति, किन्तु शुद्धं रूपं तु श्यालः इति। श्याल शब्दः शादेः श्यैन् धातोः उत्पन्नः, नाम अत्र श्यालः इति शब्दे श्यैन् धातुः, तस्य श्यालः इति रूपं सिद्ध्यति। अतः श्यालः इत्यत्र शकारादिः एव श्याल शब्दः। प्रसिद्धः श्लोकः अस्ति एव भगवद्गीतायां, मातुरा श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा इति। एतत् अस्माभिः तत्र स्मर्तुं शक्यते। अतः श्यालः इति शकारान्तः एव शब्दः। श्मश्रु इत्यस्य अर्थः आङ्ग्लभाषायां मुस्ताच् इति उच्यते। श्मश्रु इति तस्य संस्कृतं रूपम्। दीर्घ श्मश्रुवन्तः ऋषयः अस्माभिः चित्रेषु दृश्यन्ते एव। अग्रिमं पदं स्वीकुर्मः। श्वशुरः इति। स्वशुरः इति रूपं नास्ति। श्वशुरशब्दः अपि शकारादिः न तु सकारादिः, अतः श्वशुरः इत्येव शुद्धं रूपम्। तथैव श्वश्रूः इत्यपि। श्वश्रू शब्दोऽपि शकारादिः, उकारान्त स्त्रीलिङ्गः इत्यतः विसर्गस्य श्रवणं भवति। श्वश्रूः इति शुद्धं रूपम्। अन्यदस्ति पदं प्रसिद्धं श्मशानम् इति। श्मशानम् इति कदाचित् उच्यते, तथा लेखनं वा उच्चारणं वा दोषाय। शवाः यत्र शेरते तत् श्मशानं, तच्च शकारादिः। सकारादिः कुत्रापि न दृष्टः, अतः श्मशानम् इति शकारादिः एव शब्दः शुद्धः। एतावत्पर्यन्तं ये विषयाः उक्ताः तेषु कस्यापि सन्देहः अस्ति चेत् हस्तम् उत्तोलयितुम् अर्हन्ति। ज्योत्स्ना महोदया सन्देहं प्रश्नम्। नमस्ते, क्षम्यतां पुनः पृच्छामि, किन्तु प्रथमपुटे भवान् पुनः गच्छति वा? तत्र कणिनम् इति लिखितम् अस्ति, अतः मम सन्देहः वर्तते। कठिनं किल? सत्यं, तत्र दोषः अस्ति, सम्यक् करोमि। तदेव अहं चिन्तितवती। अस्तु, तावदेव। अस्तु, धन्यवादः।
अत्र सुरेन्द्रनाथ महोदयस्य प्रश्नः अस्ति कल्हारः इति विषये, तदहं दृष्ट्वा पुनः वदामि। मोहनन् महोदयः। नमस्ते। नमस्ते। श्वश्रूः नाम किम्? श्वश्रूः इत्यस्य अर्थः पत्युः अथवा पत्न्याः माता। माता, ओके, मदर। मुत्तुलक्ष्मी महोदय। मुत्तुलक्ष्मी महोदया सन्देहं प्रकटयति, किन्तु स्वयं म्यूट् कृतवती अस्ति, अतः न श्रूयते। अन्येषां प्रश्नाः न सन्ति इति मत्वा अग्रे गच्छामः। ह्रस्वः इति बहुधा प्रयुज्यते भ्रमवशात्, तथा न प्रयोक्तव्यम् अथवा न लेखनीयम्। ह्रस्वः इत्येव शुद्धं रूपम्। ह्रस्वः इत्यत्र ह्रस धातुः, सः रेफयुक्तः न तु ऋकारयुक्तः, अतः ह्रस्वः इति ऋकारयुक्तस्य शब्दस्य प्रयोगः न करणीयः, लेखनं वा न करणीयम्। रेफः एव प्रयोक्तव्यः ह्रस्वः इति। वयं प्रायः समासप्रकरणं पठितवन्तः स्मः। तत्र प्रसिद्धः समासः अस्ति बहुव्रीहिसमासः। बहुर्व्रीहिः इति भ्रमवशात् दोषः क्रियते। तत्र समासस्य नाम बहुव्रीहिः इति। बहुव्रीहिः इत्येव शुद्धं। सूत्रमपि अस्ति पाणिनेः, शेषो बहुव्रीहिः इति। अतः बहुर्व्रीहिः इत्यादि प्रयोगाः अज्ञानतः एव। बोधनम् इति प्रसिद्धम् अस्ति एव पदं, प्रबोधनम् इत्येव, न तु प्रबोधनम् इति। अत्र बुध धातुः, तत्र बकारः अल्पप्राणः न तु महाप्राणः, अतः प्रबोधनम् इत्येव शुद्धं रूपम्। मुत्तुलक्ष्मी महोदयायाः प्रश्नः अस्ति ब्रह्मा इति विषये। उच्चारणं तु ब्रह्मा इत्येव। अग्रिमं पदं पश्यामः। अगाधः इति शुद्धं रूपम्। अगाधः इति कदाचित् दोषेण प्रयोगः भवति, तथा न प्रयोक्तव्यं न वा लेखनीयम्। अगाधः इत्यत्र गाध इति धातुः, तत्र गकारः कवर्ग तृतीयः गकारः। गकारस्य महाप्राणधातु भ्रान्त्या एव, अतः अगाधः इत्येव शुद्धं रूपम्। सिंहस्य गर्जनं प्रसिद्धमेव, किन्तु कदाचित् तस्य प्रयोगे अथवा लेखने वयं गर्जनम् इति लिखामः, तच्च रूपम् अशुद्धं। गर्जनम् इत्येव शुद्धं रूपम्। गर्जनम् इत्यत्र गर्ज धातुः, तत्र गकारः अल्पप्राणः। व्याघ्रादीनां स्वभावः कठोरः भवति इति भ्रान्त्या गर्जनशब्दे महाप्राणप्रयोगः, तत्तु बालिशः एव प्रयोगः, अतः गर्जनम् इत्येव शुद्धं रूपं। गर्जनम् इति रूपं नास्ति।
अग्रिमं पदं स्वीकुर्मः निश्वस्य अत्र निश्वस्य इत्यत्र श्वसधातुः निस् इति उपसर्गः श्वसधातौ आदौ षकारः अस्ति एव निस् इत्यत्र उपसर्गे यः सकारः तस्य लोपः तु नास्ति अतः सकारः सः सकारः विसर्गरूपेण अथवा षकाररूपेण दृश्यते अतः रूपद्वयं भवति निश्वस्य अथवा निश्वस्य इति निश्वस्य इति एतादृशं रूपम् अशुद्धम् अग्रिमं पदं पश्यामः शत्रुप्रत्ययः इति शत्रुशानचिति प्रसिद्धौ प्रत्ययो स्तः व्याकरणे सः भ्रान्त्या कदाचित् शत्रुप्रत्ययः इति अस्माभिः लिख्यते अथवा उच्चार्यते तथा न उच्चारणीयम् अथवा न लेखनीयं शत्रुप्रत्ययः शत्रुप्रत्ययः इत्यत्र प्रत्ययस्य नाम शत्रु इति न तु शत्रु इति वैरि इत्यस्य अर्थस्य बोधकं पदं शत्रुः इति भ्रान्त्या कदाचित् तथा प्रयोगः भवति किन्तु प्रत्ययस्य नाम तु शत्रु इत्येव प्रसिद्धं पदमस्ति नाणकम् इति बहुधा प्रादेशिकभाषा प्रभावतः नाण्यकम् इति उच्यते तद् रूपम् अशुद्धं नाणकम् इत्येव नाणकं नाम मुद्राङ्कितं वस्तु प्रयोगः अस्ति मृच्छकटिके एषा नाणकमौषिका इति अतः नाणकम् इत्येव रूपं शुद्धम् अन्यदस्ति प्रसिद्धं पदं कोट्यधिपतिः इति प्रादेशिकभाषा प्रभावतः कदाचित् कोट्याधिपतिः इति अस्माभिः प्रयुज्यते किन्तु शुद्धं रूपं तु कोट्यधिपतिः कोटि अधिपतिः कोट्यधिपतिः सन्धेः अनन्तरमपि आकारस्य प्रसक्तिः नास्ति आधिपतिः इति शब्दः नास्त्येव अतः कोट्यधिपतिः इत्येव शुद्धं रूपम् सुरेन्द्रनाथ महोदयस्य प्रश्नः आसीत् तत्र धात्वर्थविषये तदपि किञ्चित् पश्यामः अगाधः इति प्रश्नः अगाधः इत्यस्य कः अर्थः इति प्रश्नः आसीत् बहु इति अगाधः इत्यस्य शब्दस्य अर्थः अनफैथमेबल वेरी डीप इत्यादि अर्थाः कोशे दत्ताः सन्ति गभीरं गंभीरम् इत्यादयः शब्दाः दत्ता तस्य अर्थाः दत्ताः सन्ति शृणोति इति श्रुधातोः बहूनि रूपाणि अत्र दत्तानि यत्र बहुधा अस्माभिः दोषः क्रियते एकैकशः रूपाणि क्रमशः पश्यामः शृणोति इति अस्माभिः एवमेव लेखनीयं न तु एवं शृणोति इति वा शृणोति इति वा न लेखनीयं शृणोति इत्येव शुद्धं रूपं यद्यपि धातुः श्रु तथापि श्रुवः श्रुच इति पाणिनीयसूत्रेण श्रु इति आदेशः भवति आदेश अनन्तरं शृणोति इति रूपं भवति अतः शृणोति इति शुद्धं रूपम् रेफयुक्तस्य रूपस्य प्रसक्तिः एव नास्ति इत्यतः शृणोति इति वा लेखनम् अशुद्धम् अतः एतदेव शुद्धं रूपं शृणोति इति एतद्वयं रूपमपि अशुद्धं किन्तु श्रुतवान् इत्यत्र श्रुतवान् इत्येव शुद्धं रूपम् श्रु इति आदेशः अत्र नास्ति सूत्रं किमस्ति श्रुवः श्रुच इति सः श्रु इति आदेशः
शप् प्रत्यये परे एव भवति इत्यतः अत्र तु शप् प्रत्ययः नास्ति इत्यतः श्रुतवान् इत्येव शुद्धं रूपम्। श्रु इति आदेशः अत्र न भवति। किन्तु अग्रिमम् उदाहरणं यदि पश्यामः शृण्वन् इति। शृण्वन् इत्यत्र श्रु इति आदेशः भवति, अतः शुद्धं रूपं शृण्वन् इति। अग्रिमम् एकम् उदाहरणं पश्यामः श्रुधातुसम्बद्धमेव श्रुत्वा इति। श्रुत्वा इत्यत्र श्रु इति आदेशः न भवति, यतः तत्र शपः प्रसक्तिः नास्ति, अतः श्रुत्वा इत्येव शुद्धं रूपम्। एवं श्रुधातुविषये 4 रूपाणि दृष्टानि अस्माभिः। तत्सर्वत्रापि नियमः अस्माभिः स्मरणीयः। यत्र शपः प्रसक्तिः अस्ति तत्र श्रुवः श्रुच इति आदेशः भवति, अतः शृणोति इत्यत्र श्रु इति आदेशः। अन्यत्र श्रुतवान् श्रुत्वा इत्यत्र श्रु इत्येव रूपम्। शृण्वन् इत्यत्र श्रु इति आदेशः अस्ति इत्यतः शृण्वन् इति रूपम्। वेदार्थकः श्रुतिः इति शब्दः तत्र रेफः एव लेखनीयः, न तु स्वरः। शकारः रकारः उकारः श्रुतिः इत्येव शुद्धं रूपम्। सुरेन्द्रनाथ महोदयस्य प्रश्नः आसीत् श्रुतिः इति रूपं कीदृशं रूपम् इति। श्रुतिः इति शकारः रकारः उकारश्च। सुमति महोदयायाः प्रश्नः अस्ति, कृपया पृच्छतु। नमस्ते। नमस्ते। श्रुत्वा शृण्वन् अत्र it's different. In certain cases, shru is ashuddham. In certain cases, the one without the lower mark is ashuddham. In the previous slide. तत्र सर्वत्रापि अग्रे अस्माभिः कः प्रत्ययः अस्ति इति द्रष्टव्यं। तत्र शप् इति प्रत्ययः भवति शृणोति इत्यत्र। यदा शप् प्रत्ययः भवति तदा श्रु इति आदेशः भवति। यदा शप् प्रत्ययः नास्ति तदा श्रु इति आदेशः न भवति इति सामान्यः नियमः। भवत्याः उत्तरं प्राप्तम् इति चिन्तयामि। तत्र पाणिनीयं सूत्रं भवति शप् इति प्रत्ययः आदेशः भवति, प्रत्ययस्य आदेशः भवति। यदा शप् प्रत्ययः भवति तदा एव श्रुवः श्रुच इति सूत्रं प्रवर्तते, तदा एव श्रु इति आदेशः। यदा शप् प्रत्ययः नास्ति, उदाहरणार्थं श्रुतवान् इत्यत्र, तत्र शप् प्रत्ययः नास्ति, अतः श्रु आदेशः न भवति। तथैव श्रुत्वा इत्यत्रापि शप् प्रत्ययः नास्ति इत्यतः श्रुत्वा इत्येव रूपम्। शप् प्रत्यय अर्थं किम्? शप् इति कश्चन प्रत्ययः व्याकरणे। कर्तरि शप् इति सूत्रेण शप् इति प्रत्ययः भवति। कर्तृर्थे सार्वधातुके परे धातोः शप् स्यात् इति लट् लकार, यदा लट् लकारस्य आरम्भः तिङन्तप्रकरणे एषः विषयः भवति। शप् इति प्रत्ययः अस्ति चेत् तदा एतादृशानि रूपाणि भवन्ति। श्रुवः श्रुच इति सूत्रं तत्र प्रवर्तते। तिङन्तप्रकरणे एषः विषयः अस्ति, शप् इति प्रत्ययः। So exception only श्रुत्वान्। एक्सेप्शन इति नास्ति। यदि शप् इति प्रत्ययः अस्ति
तर्हि श्रुवः श्रुच शृणोति शृण्वन् इति एतद्वयम् उदाहरणम् अत्र दत्तमस्ति। इतोपि अन्यानि उदाहरणानि भवितुम् अर्हन्ति। यदि शप् अस्ति तर्हि श्रृ इति आदेशः, शप् नास्ति चेत् आदेशः नास्ति। श्रुतवान् श्रुत्वा इति रकारः रेफः एव भवति इति। ओके ओके, धन्यवाद धन्यवाद। उच्चारणकाले तथा भेदः न ज्ञायते। तत्र श्रीलक्ष्मी महोदयायाः प्रश्नः अस्ति, श्रुत्वा श्रुत्वा इति अशुद्धं शुद्धं रूपमिति। उच्चारणकाले तथा महान् भेदः न ज्ञायते। एते सर्वेपि लेखनदोषाः अत्र स्वीकृताः। उच्चारणं तथा उच्चारणेन ज्ञायते एव इति नास्ति। यदि शप् अस्ति तर्हि श्रृ इति लेखनीयं, स्वरः लेखनीयः। यदि शप् नास्ति व्यञ्जनं लेखनीयम् इति नियमः अस्माभिः सम्यक् ज्ञातव्यः। अग्रिमं पदं पश्यामः, गृह्णन् इति। गृह्णन् इति केचन लिखन्ति, तथा लेखनम् अशुद्धं। ग्रहधातोः शत्रुप्रत्यये सम्प्रसारणं भवति। अत्र एकः विषयः नूतनः अस्माभिः ज्ञातव्यः। वयं सर्वे प्रायः यण् सन्धिं पठितवन्तः सन्धिप्रकरणे। इ उ ऋ लृ इत्येतेषां स्थाने य व र ल इति यणादेशः भवति, यण् सन्धिः भवति इति वयं जानीमः एव। यदि तस्य विरुद्धं भवति तस्य नाम सम्प्रसारणम्। सम्प्रसारणम् इति काचित् संज्ञा। य व र ल एतेषां स्थाने इ उ ऋ लृ यदि आदेशः भवति एतेषां वर्णानां, तस्य नाम सम्प्रसारणम् इति। अस्मिन् गृह्णन् इति पदे सम्प्रसारणं भवति। सम्प्रसारणं यदा भवति रकारस्य स्थाने ऋकारः स्वरः आदिष्टः भवति, तदा गृह्णन् इति रूपम्। ग्रहिज्या इति एकं दीर्घं सूत्रम् अत्र अस्ति अष्टाध्याय्यां। तेन सूत्रेण सम्प्रसारणं भवति। ग्रह इति धातुः, तत्र यः रकारः अस्ति तस्य सम्प्रसारणं भवति। सम्प्रसारणम् इत्यस्य अर्थः रकारस्य स्थाने ऋकारः भवति, तदा गृ इति रूपं भवति। गृह्णन् इति एतत् शुद्धं रूपम्। सम्प्रसारणम् इत्यस्य एषः एव अर्थः। य व र ल एतेषां वर्णानां स्थाने इ उ ऋ लृ यदि आदेशः भवति तदा सम्प्रसारणम् इति उच्यते। यथा य इत्यस्य स्थाने इ, व इत्यस्य स्थाने उ, ऋ इत्यस्य स्थाने ऋ, र इत्यस्य स्थाने ऋ, लृ इत्यस्य स्थाने ल, एतत् सम्प्रसारणम् इति उच्यते। यण् सन्धेः विरुद्धं यण् सन्धौ ये वर्णाः अस्माभिः दृष्टाः इ उ ऋ लृ एतेषां स्थाने य व र ल इति भवति। सम्प्रसारणं नाम तस्य विरुद्धं, तदेव सम्प्रसारणम् इति कथ्यते। अत्र गृह्णन् इत्यत्र ग्रहधातुः ग्र इत्यस्य स्थाने र इत्यस्य स्थाने ऋ स्वरः भवति, गृह्णन् इति रूपम्। किन्तु ग्रहीतुम् इति एकं रूपम् अत्र दृश्यते। अत्र तु सम्प्रसारणं न भवति। धातुः एषः एव, ग्रहधातुः एव, तुमुन् प्रत्ययः। ग्रहधातोः तुमुनि न सम्प्रसारणं न भवति। ग्रहीतुम् इत्येव शुद्धं रूपम्। तथैव ग्रहधातोः एव अन्यानि त्रीणि रूपाणि दत्तानि सन्ति। ग्रहीतव्यम्। ग्रहधातोः तव्यत् प्रत्यये सम्प्रसारणं न भवति, अतः ग्रहीतव्यम् इत्येव शुद्धं रूपम्। किन्तु गृहीतवान् इत्यत्र सम्प्रसारणं भवति। ग्रहधातुः
तस्य यथा पूर्वम् उक्तं ग्रहीज्या इति सूत्रेण सम्प्रसारणं भवति। गृहीतवान् इति शुद्धं रूपं, गृहीतवान् इत्येव शुद्धं रूपं। किन्तु अग्रिमे उदाहरणे ग्रहीष्यति इत्यत्र सम्प्रसारणं न भवति, अतः ग्रहीष्यति इत्येव रेफयुक्तं रूपम् एव शुद्धं रूपम्। प्रसिद्धं क्रियापदं रोदिति इति। रुदति रोदति इति बहुधा दोषः अस्माभिः क्रियते, अत्र शुद्धं रूपं रोदिति इत्येव। अश्रुविमोचनार्थकस्य रुदधातोः लटि प्रथम एकवचने इट् भवति। रोदीति दि इति अस्ति खलु इकारः, सः इट् इति व्याकरणशास्त्रे उच्यते। रुदादिभ्यः सार्वधातुके इति सूत्रेण इकारः इट् अत्र भवति। रोदिति एषः धातुः रुदधातुः, रोदिति इति रूपम्। रुदति अथवा रोदति इति अशुद्धं, रोदिति इत्येव शुद्धं रूपम्। अग्रिमं पदम् आप्रच्छनं। प्रच्छ इति धातुः, तस्य सम्प्रसारणं न भवति। आपृच्छनम् इति शुद्धं रूपं न, आप्रच्छनम् इत्येव शुद्धं रूपम्। आङ्ग्लभाषायां प्रसिद्धं पदमस्ति सेण्ड् आफ् इति, बहुत्र क्रियते कार्यक्रमः, तस्य संस्कृतं पदम् एतद् भवति आप्रच्छनम् इति। एषः प्राचीनः संस्कृतशब्दः आप्रच्छनम् इति। बहुधा अस्माभिः बद्धव्यम् इति अशुद्धं रूपं प्रयुज्यते। बद्धव्यम् इति न, बन्धधातुः नकारसहित एव, तव्यत् प्रत्यये सत्यपि नकारलोपः न भवति, अतः बन्धव्यम् इत्येव शुद्धं रूपम्। द्वित्राणि पदानि दृष्ट्वा एतां कक्षां समापयामः। बन्धधातोः विषयः पूर्वमुक्तः। बद्धुम् इत्यपि अशुद्धमेव रूपं। नकारसहितस्य बन्धधातोः तुमुन् प्रत्यये नकारलोपः न भवति, अतः बन्धुम् इत्येव शुद्धं रूपम्। बहुधा अस्माभिः लिखिष्यति इति मिलिष्यति इति असाधुप्रयोगाः क्रियन्ते अथवा लिख्यन्ते, तथा न लेखनीयं। लेखिष्यति लिख धातोः लृट् लकारे पुगन्तलघूपधस्य च इति सूत्रेण गुणः भवति, तदा लेखिष्यति इति शुद्धं रूपं। तथैव मेलिष्यति इत्यपि शुद्धं रूपं। मेलिष्यति इत्यत्र मेलु धातुः, तस्य लृट् लकारे लघूपदगुणः उपरि एतेन सूत्रेण उक्तं पुगन्तलघूपधस्य च इति। लघूपदगुणे सति मेलिष्यति इति रूपं, पूर्वोक्तं लेखिष्यति इति रूपम्। एवं लिखिष्यति मिलिष्यति इति एतद्वयमपि असाधु एव। लेखिष्यति मेलिष्यति इति शुद्धानि रूपाणि। सुधामः इति बहुधा वयं दोषयुक्तं प्रयोगं कुर्मः। कुचेलः यः अस्ति तस्य अपरं नाम सुदामा इति। दकारः अल्पप्राणः, सुदामा इत्येव शुद्धं रूपम्। नकारान्तः शब्दः सः सुदामन् इति, अतः प्रथमा एकवचने सुदामा इत्येव रूपं। विसर्गस्य श्रवणं नास्ति। सुदामा इत्यस्य अर्थः सुष्ठु ददाति इति। सुदामा तत्र दाय् इति धातुः, डु दाय् दाने इति, दानार्थकः दाय् धातुः, मनिन् प्रत्ययः सुदामा इति रूपं। तस्य प्रातिपदिकं तु सुदामन् इति, प्रथम एकवचने सुदामा इति रूपम्। भानुमतिः इति बहुधा दोषयुक्तं रूपं प्रयुज्यते।
भानवः अस्य सन्ति इति विग्रहवाक्यं भानुमान् इति रूपं, तस्य स्त्रीत्वविवक्षायां भानुमती इत्येव शुद्धं रूपम्। तत्र उगितश्च इति सूत्रेण नी प्रत्ययः भवति, अतः भानुमती इति ईकारान्तः एव शब्दः एषः। एवम् अस्यां कक्षायां प्रायः 50 शब्दाः अस्माभिः दृष्टाः। आदौ तान्त्रिकदोषवशात् कक्षायाः आरम्भे कश्चन विलम्बः जातः, तदर्थं क्षमां प्रार्थयामि। अग्रिमकक्षायाम् इतोपि अधिकं पठितुं प्रयत्नं कुर्मः। उक्तेषु विषयेषु यदि केऽपि सन्देहाः सन्ति कृपया हस्तम् उत्तोलयन्तु। सन्देहसमाप्त्यनन्तरं कक्षां समापयामः। एतां कक्षां अत्र समापयामः। अग्रिमे सप्ताहे पुनः मिलामः। धन्यवादाः।